श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। पंचमः सर्गः भवनविजयः ततः समध्यं गतमंशुमन्तम् ज्योत्स्नावितानं महदुद्वमन्तम् ततः समध्यं गतमंशुमन्तम् ज्योत्स्नावितानं महदुद्वमन्तम् ददर्श धीमान् दिवि भानुमन्तम् गोष्ठे वृषं मत्तमिव भ्रमन्तम् ददर्श धीमान् दिवि भानुमन्तम् गोष्ठे वृषं मित्तमिव भ्रमन्तम् ततः समध्यं गतमंशुमन्तम् ज्योत्स्नावितानं महदुद्वमन्तम् ददर्श धीमान् दिवि भानुमन्तम् घोषे वृषं मत्तमिव भ्रमन्तम् लोकस्य पापानि विनाशयन्तम् महोदधिं चापि समेधयन्तम् लोकस्य पापानि विनाशयन्तम् महोदधिं चापि समेधयन्तम् भूतानि सर्वाणि विराजयन्तम् ददर्श शीतांशुमथाभियान्तम् भूतानि सर्वाणि विराजयन्तम् ददर्श शीतांशुमथाभियान्तम् लोकस्य पापानि विनाशयन्तम् महोदधिं चापि समेधयन्तम् भूतानि सर्वाणि विराजयन्तम् ददर्श शीतांशुमथाभियान्तम् या भाति लक्ष्मीर्भुवि मन्दरस्था तथा प्रदोषेषु च सागरस्था या भाति लक्ष्मीर्भुवि मन्दरस्था तथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था प्रराजसा चारुनिशाकरस्था तथैव तोयेषु च पुष्करस्था प्रराजसा चारुनिशाकरस्था तथैव तोयेषु च पुष्करस्था प्रराजसा चारुनिशाकरस्था या भाति लक्ष्मीर्भुवि मन्दरस्था तथा प्रदोषेषु च सागरस्था तथैव तोयेषु च पुष्करस्था प्रराजसा चारुनिशाकरस्था हंसो यथा राजत पञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः हंसो यथा राजत पञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्भुरस्तः वीरो यथा गर्वितकुञ्जरस्थः चन्द्रोऽपि बभ्राज तथाम्बरस्थः वीरो यथा गर्वितकुञ्जरस्थः
चन्द्रोऽपि बभ्राज तताम्बरस्थः चन्द्रोऽपि बभ्राज तताम्बरस्थः हंसो यथा राजत पञ्जरस्थः सिंहो यथा मन्दरकन्दरस्थः वीरो यथा गर्वित कुञ्जरस्थः चन्द्रोऽपि बभ्राज तताम्बरस्थः स्थितः ककुद्मानिव तीक्ष्णशृङ्गः स्थितः तीक्ष्णशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः स्थितः ककुद्मानिव तीक्ष्णशृङ्गः स्थितः तीक्ष्णशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गः अस्तीव जाम्बूनदबद्धशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः हस्तीव जाम्बूनदबद्धशृङ्गः अस्तीव जाम्बूनदबद्धशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः स्थितः तीक्ष्णशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः अस्तीव जाम्बूनदबद्धशृङ्गः रराजचन्द्र परिपूर्णशृङ्गः विनष्टशीताम्बुतुषारपङ्कः विनष्टशीताम्बुतुषारपङ्कः महाग्रहग्राह विनष्टपङ्कः महाग्रहग्राह विनष्टपङ्कः विनष्टशीताम्बुतुषारपङ्कः विनष्टशीताम्बुतुषारपङ्कः महाग्रहग्राह विनष्टपङ्कः महाग्रहग्राह विनष्टपङ्कः प्रकाशलक्ष्म्याश्रय निर्मलाङ्कः प्रकाशलक्ष्म्याश्रय निर्मलाङ्कः रराजचन्द्रो भगवान् शशाङ्कः रराजचन्द्रो भगवान् शशाङ्कः प्रकाशलक्ष्म्याश्रय निर्मलाङ्कः प्रकाशलक्ष्म्याश्रय निर्मलाङ्कः रराजचन्द्रो भगवान् शशाङ्कः रराजचन्द्रो भगवान् शशाङ्कः विनष्टशीताम्बुतुषारपङ्कः महाग्रहग्राह विनष्टपङ्कः प्रकाशलक्ष्म्याश्रय निर्मलाङ्कः रराजचन्द्रो भगवान् शशाङ्कः शिलातलं प्राप्य यथा मृगेन्द्रः शिलातलं प्राप्य यथा मृगेन्द्रः महार्णं प्राप्य यथा गजेन्द्रः महारणं प्राप्य यदा गजेन्द्रः शिलातलं प्राप्य यथा मृगेन्द्रः शिलातलं प्राप्य यथा मृगेन्द्रः महार्णं प्राप्य यथा गजेन्द्रः महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः तथा प्रकाशो विरराजचन्द्रः राज्यं समासाद्य यथा नरेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः तथा प्रकाशो विरराजचन्द्रः शिलातलं प्राप्य यथा मृगेन्द्रः महारणं प्राप्य यथा गजेन्द्रः राज्यं समासाद्य यथा नरेन्द्रः तथा प्रकाशो विरराजचन्द्रः प्रकाशचन्द्रोदय नष्टदोषः प्रकाशचन्द्रोदय नष्टदोषः प्रवृद्धरक्ष पिशिताशदोषः प्रवृद्धरक्ष पिशिताशदोषः प्रकाशचन्द्रोदय नष्टदोषः प्रकाशचन्द्रोदय नष्टदोषः प्रवृद्धरक्ष पिशिताशदोषः प्रवृद्धरक्ष पिशिताशदोषः रामाभिरामेरितचित्तदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः स्वर्गप्रकाशो भगवान् प्रदोषः रामाभिरामेरितचित्तदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो
स्वर्गप्रकाशो भगवान् प्रदोषः स्वर्गप्रकाशो भगवान् प्रदोषः प्रकाशचन्द्रोदय नष्टदोषः प्रवृद्धरक्ष पिशिताशदोषः रामाभिरामेरितचित्तदोषः स्वर्गप्रकाशो भगवान् प्रदोषः तन्त्री स्वना कर्णसुखा प्रवृत्ताः तन्त्रीस्वना कर्णसुखा प्रवृत्ताः स्वपन्ति नार्यपतिभिः सुकृताः स्वबन्धिनार्यपदिभिः सुवृत्ताः तन्त्री स्वना कर्णसुखा प्रवृत्ताः तन्त्रीस्वना कर्णसुखा प्रवृत्ताः स्वपन्ति नार्यपतिभिः सुवृत्ताः स्वबन्धिनार्यपदिभिः सुवृत्ताः नक्तं चरश्चापि तथा प्रवृत्ताः नक्तं चराशापि तथा प्रवृत्ताः विहर्तुमत्यद्भुतरौद्रवृत्ताः विहर्तुमद्यद्भुतरौद्रवृत्ताः नक्तं चराश्चापि तथा प्रवृत्ताः नक्तं चराश्चापि तथा प्रवृत्ताः विहर्तुमत्युद्भुतरौद्रवृत्ताः विहर्तुमद्यद्भुतरौद्रवृत्ताः तन्त्रीस्वना कर्णसुखा प्रवृत्ताः स्वबन्धिनार्यपदिभिः सुवृत्ताः नक्तं चराशापि तथा प्रवृत्ताः विहर्तुमद्यद्भुतरौद्रवृत्ताः मत्तप्रमत्तानि समाकुलानि मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासनसङ्कुलानि रथाश्वभद्रासनसङ्कुलानि मत्तप्रमत्तानि समाकुलानि मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासनसङ्कुलानि रथाश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिकुलानि ददर्श धीमान् सकपिकुलानि वीरश्रिया चापि समाकुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिकुलानि ददर्श धीमान् सकपिकुलानि मत्तप्रमत्तानि समाकुलानि रथाश्वभद्रासनसङ्कुलानि वीरश्रिया चापि समाकुलानि ददर्श धीमान् सकपिकुलानि परस्परं चादिकमाक्षिपन्ति परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति परस्परं चाधिकमाक्षिपन्ति परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति परस्परं चाधिकमाक्षिपन्ति भुजांश्च पीनानधिविक्षिपन्ति मत्तप्रलापानधिविक्षिपन्ति मत्तानि चान्योन्यमधिक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति रक्षांसि वक्षांसि च विक्षिपन्ति गात्राणि कान्तासु च विक्षिपन्ति
विक्षिपन्ति रूपाणि चित्राणि च विक्षिपन्ति दृढानि चापानि च विक्षिपन्ति ददर्श कान्ताश्च समालपन्त्यः ददर्श कान्ताश्च समालपन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः ददर्श कान्ताश्च समालपन्त्यः ददर्श कान्ताश्च समालपन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः सुरूपवक्त्रांश तथा हसन्त्यः स्वरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धा पराश्चापि विनिश्वसन्त्यः क्रुद्धा पराश्चापि विनिश्वसन्त्यः सुरूपवक्त्रांश तथा हसन्त्यः स्वरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धा पराश्चापि विनिश्वसन्त्यः क्रुद्धा पराश्चापि विनिश्वसन्त्यः ददर्श कान्ताश्च समालपन्त्यः तथा परास्तत्र पुनः स्वपन्त्यः स्वरूपवक्त्राश्च तथा हसन्त्यः क्रुद्धा पराश्चापि विनिश्वसन्त्यः महागजैश्चापि तथा नदद्भिः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः सुपूजितैश्चापि तथा सुसद्भिः महागजैश्चापि तथा नदद्भिः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः सुपूजितैश्चापि तथा सुसद्भिः रराजवीरैश्च विनिश्वसद्भिः राजवीरैश्च विनिश्वसद्भिः हृदो भुजङ्गैरिव निश्वसद्भिः हृदो भुजङ्गैरिव निश्वसद्भिः रराजवीरैश्च विनिश्वसद्भिः राजवीरैश्च विनिश्वसद्भिः हृदो भुजङ्गैरिव निश्वसद्भिः हृदो भुजङ्गैरिव निश्वसद्भिः महागजैश्चापि तथा नदद्भिः सुपूजितैश्चापि तथा सुसद्भिः राजवीरैश्च विनिश्वसद्भिः हृदो भुजङ्गैरिव निश्वसद्भिः बुद्धिप्रधानान् रुचिराभिधानान् बुद्धिप्रदानान् रुचिराभिधानान् संश्रद्धदानान् जगतप्रधानान् संश्रद्धदानान् जगदप्रधानान् बुद्धिप्रधानान् रुचिराभिधानान् बुद्धिप्रदानान् रुचिराभिधानान् संश्रद्धदानान् जगतप्रधानान् संश्रद्धदानान् जगदप्रधानान् नानाविधानान् रुचिराभिधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुरीयातु दानान् ददर्श तस्यां पुरीयातु दानान् नानाविधानान् रुचिराभिधानान् नानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुरीयातु दानान् ददर्श तस्यां पुरीयातु दानान् बुद्धिप्रदानान् रुचिराभिधानान् संश्रद्धदानान् जगदप्रधानान् ज्ञानाविधानान् रुचिराभिधानान् ददर्श तस्यां पुरीयातु दानान्